नमः सर्वेभ्यः। अस्माकं समासवर्गे भवतां सर्वेषां स्वागतम्। विषयः अस्ति पुरस्तात् अपवादाः अनन्तरान् विधीन् बाधन्ते नोत्तरान् इति परिभाषायाः अवगमनम् अस्माकं लक्ष्यं। तत्र परिभाषायाः अर्थः कः इति चेत् पूर्वपठितानि अपवादसूत्राणि अथवा विशिष्टसूत्राणि स्व अव्यवहितानि सामान्यसूत्राणि एव बाधन्ते, न तु व्यवहितानि। इत्युक्ते अष्टाध्याय्यां सामान्यतया उत्सर्गसूत्रं प्रथमतया उच्यते, तदनन्तरम् अपवादसूत्रम् उच्यते। परन्तु कदाचित् अनुवृत्तिवशात् अपवादसूत्रं पूर्वम् उच्यते, तत्पश्चात् उत्सर्गसूत्रम् उच्यते। तदानीं तत्र उत्सर्गसूत्रम् उच्यते, तदनन्तरम् अन्यत् सूत्रम् उच्यते यद् सम्बद्धम् अस्ति अपवादसूत्रस्य अपि च उत्सर्गसूत्रस्य विषये एव सम्बद्धम् अस्ति। तदानीं तत्र अपवादसूत्रं केषां सूत्राणाम् अपवादः इति प्रश्नः जायते। यतोहि विशिष्टमस्ति सूत्रम् अपवादसूत्रं। तर्हि एतादृश अपवादसूत्रं केवलम् एकस्य सूत्रस्य अपवादः वा, नो चेत् अन्येषां सूत्राणाम् अपि अपवादः वा इति प्रश्नः कदाचित् जायते। तदानीम् अस्याः परिभाषायाः प्रयोगः क्रियते। अपवादसूत्रम् इति यदा अस्ति तदानीं तस्य आकाङ्क्षा भवति, मम अहं किं सूत्रं बाधयामि, अहं कस्य बाधकं भवामि इत्यत्र आकाङ्क्षा भवति अपवादसूत्रस्य। तदानीं तादृशी आकाङ्क्षा पूरिता भवति यदा तत्र तस्य साक्षात् अनन्तरं यत् सूत्रं वर्तते, अनन्तरं यद् उत्सर्गसूत्रं वर्तते, सामान्यशास्त्रं वर्तते, तेन सामान्यसूत्रेण अपवादसूत्रस्य आकाङ्क्षा पूरिता भवति इति कृत्वा तत्पश्चात् तस्य पुनः आकाङ्क्षा न भवति। इत्युक्ते अन्येषां सूत्राणाम् अपवादः वा इति प्रश्नः न जायते। एकवारम् एकस्य सूत्रस्य अपवादः इति आकाङ्क्षा पूरिता अस्ति, तदानीं पुनः अन्यस्य अपवादः न भवति इति कृत्वा साक्षात् तस्य अनन्तरं यः विधिः अस्ति तस्य एव बाधकं भवति, न तु अनन्तरस्य विधेः। तदर्थम् अस्माभिः सामान्य उदाहरणं स्वीकृतमस्ति। वृद्धिरेचि इति उत्सर्गसूत्रमस्ति। अवर्णात् एचि परे पूर्वपरयोः वृद्धि एकादेशः। तस्य अपवादसूत्रमस्ति एङ्गिपररूपम् इत्यनेन अवर्णान्तात् उपसर्गात् एकारादि ओकारादि धातुरूपी परे पूर्वपरयोः एकः पररूपादेशः। वृद्धि आदेशस्य पररूपादेशः अपवादः। तदानीम् इदानीम् एते दत् यूट्सु इति सूत्रं पुनः वृद्धिकार्यम् उच्यते। अवर्णात् इण् धातोः एद् धातोः च एच् वर्णे परे तथा ऊट् शब्दे परे संहितायां पूर्वपरयोः वृद्धि एकादेशः। प्रथमतया वृद्धिरेचि इत्यनेन वृद्धिः उक्त्वा, वृद्धिकार्यम् उक्त्वा अनन्तरं पुनः वृद्धिः इति उच्यते। तदानीम् अवगम्यते यद् एते दत् यूट्सु इति सूत्रं पुनः उक्तमिति कृत्वा अवगम्यते यद् अपवादसूत्रमस्ति। तर्हि अपवादः कस्य अपवादः, वृद्धिरेचि इत्यस्य अपवादः वा, इङ्गिपररूपम् इत्यस्य अपवादः वा इति संशये जाते। तदानीम् एते दत् यूट्सु इति अपवादसूत्रं तस्य साक्षात् अनन्तरं यत् सूत्रमस्ति तस्य विषये एव अपवादः। एङ्गिपररूपम् इत्यस्य अनन्तरम् ओमाङ्गोश्च इति सूत्रं वर्तते। अवर्णात् ओम् शब्दे परे आङ् शब्दे च परे पूर्वपरयोः एकः पररूपादेशः इति पररूपादेशः पुनः उक्तः अस्ति। तर्हि एते दत् यूट्सु इति ओमाङ्गोश्च इत्यस्यापि अपवादः वा इति चेत् न, इत्यस्य अपवादः नास्ति, केवलम् एङ्गिपररूपम् इत्यस्य अपवादः। तर्हि यत्र एते दत् यूट्सु अनन्तरम् ओमाङ्गोश्च इति द्वयोः अपि प्रसक्तिः भवति, तदानीं सामान्यतया बलाबलचिन्तनम् अस्माभिः करणीयम्। ओमाङ्गोश्च इति सूत्रम् इत्यस्य अन्यत्र लब्धवकाशः अस्ति, एते दत् यूट्सु इत्यस्यापि अन्यत्र लब्धवकाशः अस्ति इति कृत्वा विप्रतिषेधे परं कार्यम् इत्यनेन ओमाङ्गोश्च इत्यस्य एव बलं भवति इति तत्र सामान्य बलाबलचिन्तनम् अस्माभिः क्रियते। एते दत् यूट्सु इति सूत्रम् ओमाङ्गोश्च इत्यस्य अपवादः नास्ति इति अस्माभिः चर्चितम्। तर्हि तदनन्तरं रात्रानहाः पुंसि इति विषये अपि चर्चा आरब्धा। तस्मात् पूर्वं वंशी भगिनी भवत्याः प्रश्नाः के सन्ति? तत्र रात्रान्हा पुंसि इत्यस्मिन् सूत्रे तत्र उत्सर्गसूत्रं परवलिङ्गद्वन्द्वतत्पुरुषोः इति भवति। यदा द्वन्द्वसमासः अस्ति तत्र तत्पुरुषसमासः अस्ति,
तर्हि तत्र किमर्थम् एवं लिखितं तत्र समाहारद्वन्द्वे समाहारद्वन्द्वे नपुंसकस्य विहित अपवाद इतरेतरयोगद्वन्द्वस्य इदं ग्राह्यं परन्तु तत्र तु समाहारद्वन्द्वे उत्सर्गसूत्रम् एतदेव भवति किल किं तस्य कुत्र पठति समाहारद्वन्द्वे नपुंसकलिङ्गस्य विहितत्वात् इतरेतरयोगद्वन्द्वस्य इदं ग्रहणम् इति अस्ति खलु हा तत्र तु प्रथमं तु उत्सर्गसूत्रं परवलिङ्गं द्वन्द्वतत्पुरुषयोः इति कार्यं भवति यदि द्वन्द्वसमासः अस्ति तस्मात् अनन्तरं यदि समाहारद्विगुः नो चेत् द्वन्द्वः अस्ति समासः तस्मिन् समये सनपुंसकम् इति कार्यं करोति किल आम् सत्यं तर्हि तत्र समाहारद्वन्द्वे नपुंसकस्य विहितत्व अपवादः तत्र दोषः विहितत्वात् अपवादः न विहितत्वात् अत्र सनपुंसकसूत्रं किं वदति समाहारे न एकनिमिषं मम ध्वनिः भवत्याः ध्वनिः सम्यक् विनयमहोदयस्य म्यूट् करणीयमासीत् प्रायः सम्यक् न श्रूयते हा अधुना वदतु कृपया न अत्र किं वदति सनपुंसकं वा भगिनि तत्र समाहारे द्विगुद्वन्द्व्य तत्र नपुंसकं भवति इति उक्तं समाहारे उक्तं खलु साक्षात् उक्तं खलु समाहारः अस्ति चेत् तदेव तत्र काशिकाकारः वदति समाहारद्वन्द्वे नपुंसकलिङ्गस्य विहितत्वात् इतरेतरद्वन्द्वस्य इदं ग्रहणं तर्हि ऋचुयोः इति सूत्रे द्वन्द्वसमासः इति उक्तं तर्हि कीदृशयोः अपि ग्रहणम् अत्र भवितुं द्वयोः अपि ग्रहणम् अत्र भवितुम् अर्हति परन्तु सनपुंसकम् इत्यनेन समाहारद्वन्द्वे नपुंसकलिङ्गता विहितत्वात् अत्र इतरेतरद्वन्द्वस्य ग्रहणम् इति उक्तम् अस्तु तत्तु समीचीनं क्षम्यतां द्वितीयप्रश्नः अस्ति मम तत्र तु सनपुंसकम् इति सूत्रे तत्र द्विगेरेकवचनम् इति विभाषासमीपे पर्यन्तम् एकवद्भावप्रकरणमस्ति एकवद्भावप्रकरणं किमस्ति भगिनि तत्र एकवचनं भवति वा एकवद्भावः इत्युक्ते समाहारार्थे एकवद्भावः इत्युक्ते समाहारः इति अर्थः किं श्रूयते वा श्रूयते भगिनि क्षम्यताम् एकवद्भावः इत्युक्ते समाहारः इत्येव अर्थः अन्यः अस्तु अन्यः अर्थः नास्ति अपि च तत्र सः इति पदस्य द्वारा द्विगुरेकवचनम् इत्यस्मात् द्विगुः तथा श्रूयते मध्ये भग्नः ओ एवं वा अधुना श्रूयते वा पुनः आगच्छामि वा भगिनि नो चेत् अधुना श्रूयते वा न श्रूयते मम ध्वनिः सम्यक् अस्तु पृष्ट्वा पुनः आगच्छामि अन्तिमप्रश्नं पृष्ट्वा पुष्पभगिनी भवत्याः ध्वनिः न श्रूयते वदतु अस्तु तत्र द्वन्द्वस्य प्राणितूर्यसेनाङ्गानाम् इत्यस्मात् द्वन्द्वः इत्यस्य परामर्शः किमर्थं परामर्शः तत्र अनुवृत्तिः अस्ति किल तत्र पूर्वसूत्रमस्ति न द्वन्द्वस्य प्राणितूर्यसेनाङ्गानाम् इत्यस्मात् इति क्रियते इत्युक्ते अत्र अनुवृत्तिः एव अर्थः अनुवृत्तिः एव अस्तु अस्तु अपकर्षः इत्युक्ते तत्र अग्रिमसूत्रात् तत्र अनुवृत्तिः भवति इति अपकर्षः इति वदामः अपकर्षः नास्ति परामर्शः इत्युक्ते तत्र अनुवृत्तिः एव अर्थः अस्ति किल भगिनि तत्र इत्युक्ते अत्र यद्यपि तत्र स एकवचनं नपुंसकम् इति अत्र उक्तं खलु स इति उक्तं खलु स इति पदमस्ति खलु सत्यं स इति पदेन कस्य ग्रहणम् इति प्रश्नः जायते खलु ओ एवम् अस्तु अस्तु ओ कस्य परामर्शः अस्ति अस्तु स इति पदेन कस्य उल्लेखः इदानीम् अहं वदामि रामः गच्छति सः खादति इति वदामः चेत् सः इति पदस्य केन सह अन्वयः अस्तु रामः इत्यनेन भवति अस्तु एवम् अत्र स इति उक्तम् अत्र स इत्यस्य केन पदेन सह अन्वयः इति प्रश्नः जायते तदानीं द्वन्द्वः इति पदेन अन्वयः इति उक्तम् अस्तु अस्तु
समीचीनम् अवगतं तावदेव अस्ति अग्रे गत्वा पश्यामि अस्तु अस्तु तर्हि इदानीं किञ्चित् अग्रे गच्छामः तत्र गृहपाठः आसीत् तत्र इदानीं तत्र त्रीणि सूत्राणि रात्राह्नः पुंसि इति प्रसङ्गे त्रीणि सूत्राणि अधीतानि सनपुंसकम् इति प्रथमं सूत्रं परवलिङ्गं द्वन्द्वतत्पुरुषयोः द्वितीयं सूत्रम् अनन्तरं रात्राह्नः पुंसि इति तृतीयं सूत्रं तर्हि तत्र सनपुंसकम् इत्यस्य अर्थः कः इति उषा भगिनी वदतु सनपुंसकं समाहार द्वन्द्व अथवा समाहारद्विगुः अस्ति चेत् तत् समासस्य लिङ्गं नपुंसकलिङ्गम् इति सनपुंसकम् इति सूत्रं वदति स इति अत्र यत् समाहार एकवद्भावः यत्र एकवद्भावः सूचितम् अस्ति समाहारद्वन्द्वस्य कृते अथवा समाहारद्विगुः कृते एकवद्भावः अस्ति चेत् सः इति एकवद्भावस्य ग्रहणं भवति सः इत्यनेन सः नपुंसकं तत् समाहारद्वन्द्वसमासः अथवा समाहारद्विगुसमासस्य कृते नपुंसकलिङ्गं भवति इति सूत्रं वदति अस्माकं इत्यनेन एकवद्भावः न द्वन्द्वः इति अर्थः ओके इत्युक्ते तत्र द्वन्द्व इति पदस्यापि ग्रहणम् अस्ति एकवद्भावः इत्यपि ग्रहणम् अस्ति इत्युक्ते द्वन्द्वसमासस्य एकवद्भावः इति अर्थः अस्तु सो केवलं एकवद्भावः केवलं द्वन्द्वः इति उक्तं चेत् तदानीं संशयः भवति खलु कीदृशद्वन्द्वः इति इतरेतर अथवा समाहार इति कृते तर्हि द्वन्द्वः यः यस्मिन् एकवद्भावः अपि अस्ति द्वन्द्वसमासे यत्र एकवद्भावः अस्ति तत् समासस्य कृते नपुंसकलिङ्गम् इति सूत्रं वदति सनपुंसकम् अस्माकम् उदाहरणम् अस्ति पञ्चगवम् इति समाहारद्विगुसमासः पूर्वपदं संख्यापदं दन्तोष्टम् इति कृते समाहारद्वन्द्वः अस्ति दन्तानाम् ओष्टानां च अनयोः समाहारः दन्तोष्टम् इति रैट् भगिनि दन्तानाम् ओष्टानाम् इति एतेषां समाहारः दन्तानां दन्तानां ओष्टयोः च इत्येतेषां ओष्टयोः आमाम् ओष्टयोः च अनयोः समाहारः दन्तोष्टम् इति दन्तोष्टम् तत्र पूर्वस्मिन् तत्र किं तत्र प्राणे तुर्याङ्ग इत्यत्र अस्ति खलु तत्र एकक्षणं मम स्क्रीन् न दृश्यते एकक्षणं तर्हि द्वन्द्वश्च इति अस्ति तत्र द्वन्द्वः अपि अस्ति द्विगुः अपि अस्ति अत्र अन्वयः द्वन्द्वः द्विगुः तर्हि द्विगोरेकवचनम् इत्यस्मात् एकवचनम् इत्यस्य अनुवृत्तिः इत्युक्तं तर्हि द्विगोरेकवचनम् इत्यस्मात् द्विगुः इत्यस्य अपि अनुवृत्तिः स्यात् अत्र स इति पदेन द्वन्द्वः द्विगुः अनयोः एकवद्भावप्रकरणम् अस्ति इति कृत्वा एकवद्भावः अपि अन्वेति द्वन्द्वश्च प्राणितूर्यसेङ्गानाम् इत्यस्मात् द्वन्द्वः ओके अण्ड् देन् द्विगोः द्विगुरेकवचनम् इति सूत्रात् द्विगुः ओके अस्तु द्वन्द्वश्च प्राणितुर्याङ्ग इति सूत्रस्य संख्या का तत्र 2417 इति 242 अस्ति 242 द्विगुरेकवचनं 241 अत्र 2496 इति उक्तं जस्ट् टैपो देर् विभाषा समीपे इति विभाषा समीपे 2416 I don't know maybe to read that maybe 96 or 16 it's 16 okay विभाषा समीपे इत्युक्ते तत्र मम स्क्रीन् पुनः क्लेशः एकक्षणं
दृश्यते तत्र एकवद्भावः क्षणं तत्र सः इति पदस्य द्वारा द्विगुरेकवचनम् इत्यस्मात् द्विगुः तथा द्वन्द्वश्च प्राणितेन तुर्यसेनाङ्गानाम् इत्यस्मात् द्वन्द्वः इत्यस्य परामर्शः क्रियते अनन्तरं द्विगुरेकवचनम् इत्यस्मात् सूत्रात् विभाषासमीपे इति पर्यन्तम् एकवद्भावस्य प्रकरणम् अस्ति अतः अत्र स इति पदेन द्विगुः द्वन्द्वः इत्यनयोः एकवद्भावः इत्यपि स्वीकृत्य तस्य एकवचनं नपुंसकं च भवति द्विगुः द्वन्द्वः अस्तु भगिनि तत्र एकवद्भावप्रकरणे एव द्विगुरेकवचनं द्वन्द्वश्च प्राणितुर्यसेनाङ्गानाम् इति सूत्रद्वयमपि वर्तते अतः द्विगुः इति वयं स्वीकुर्मः चेत् एकवद्भावस्य एव स्वीकुर्मः द्विगोः एकवद्भावः द्वन्द्वस्य च एकवद्भावः अस्तु भगिनि प्रश्नः वा भगिनी तत्र सः इत्यनेन तत्र द्विगुः अपि द्वन्द्वश्च इति परामर्शः जायते तर्हि तत्र सः किमर्थम् उक्तं तौ इति वक्तव्यं किल किम् सः नपुंसकम् इति सूत्रे उक्तं किल सः इत्यनेन द्विगोः अपि च न तत्र द्वन्द्वश्च इति सूत्रे एव स इति पदेन द्वन्द्वश्च इत्यस्य अन्वयः पूर्वस्मिन् सूत्रे द्वन्द्वश्च तुर्यसेनाङ्गानाम् इति अस्ति खलु द्वन्द्वश्च इत्यनेन चकारग्रहणेन द्विगुः इत्यस्य अपि ग्रहणं भवति ओ अस्तु अस्तु द्वन्द्वश्च अस्तु अस्तु भगिनि अस्तु अतः एव अत्र तत्र द्विगोः इति द्विगोरेकवचनम् इत्यस्मात् द्विगुः तथा द्वन्द्वश्च प्राणि इत्यस्मात् द्वन्द्वः इति उक्तं वस्तुतः द्वन्द्वश्च इति सूत्रेण चकारग्रहणेन द्विगुः इत्यस्य अपि ग्रहणं द्वन्द्वद्विगुः द्वयोः अपि ग्रहणं स इति पदेन यतोहि द्वन्द्वः द्विगुः प्राणितुर्यसेनाङ्गानाम् इति अस्ति खलु आम् आम् सत्यम् इति कृत्वा स इत्यनेन द्वन्द्वः द्विगुः द्वयोः अपि ग्रहणम् अस्तु अवगतम् अस्तु तर्हि इदानीम् अग्रिमसूत्रमस्ति तत्र परवलिङ्गद्वन्द्वतत्पुरुषयोः इति सूत्रं तत्र मेहुल् महोदय वदतु सूत्रार्थः आं भगिनि अत्र परवलिङ्गद्वन्द्वतत्पुरुषयोः श्रूयते खलु भगिनि नमस्कारः आमां नमस्कारः अत्र द्वन्द्वस्य इत्युक्ते द्वन्द्वसमासस्य अपि च तत्पुरुषसमासस्य इत्युक्ते तस्मिन् समासे यः उत्तरपदमस्ति तस्य यत् लिङ्गम् अस्ति तदेव समस्तपदस्य अपि लिङ्गं भवति इति परवलिङ्गं द्वन्द्वतत्पुरुषयोः इति सूत्रं वदति तर्हि अत्र अनुवृत्तिसहितसूत्रं पश्येम चेत् द्वन्द्वतत्पुरुषयोः परवत् लिङ्गम् इति अस्ति तर्हि तेन जानीमः पर इत्युक्ते उत्तरपदं यदस्ति तस्य यत् लिङ्गमस्ति तदेव लिङ्गं समस्तपदस्य भवति कदा इत्युक्ते द्वन्द्वसमासे अपि च तत्पुरुषसमासे एतादृश समस्तपदस्य निर्णयम् एतेन सूत्रेण भवति इति अस्ति खलु भगिनि सम्यक् उदाहरणमपि वदतु अस्तु उदाहरणमस्ति अत्र कुक्कुटमयूर्यौ इमे अपि च मयूरी कुक्कुटौ इमे तर्हि अत्र पश्येम चेत् कुक्कुट अपि च मयूरी इति दीर्घ ईकारान्तपदं कुक्कुट इति पुल्लिङ्गपदमस्ति मयूरी इति स्त्रीलिङ्गपदमस्ति दीर्घ ईकारान्त अत्र द्वयमपि समस्तपदे द्विवचने भवति खलु तर्हि नदीनद्यौ इति द्विवचने नद्यौ इति यत् भवति तथैव मयूर्यौ इति भवति अतः एव अत्र समस्तपदे कुक्कुटमयूर्यौ इति अस्ति समस्तपदं यतोहि उत्तरपदं यद् स्त्रीलिङ्गे अस्ति अतः समस्तपदस्य अपि लिङ्गं द्विवचने स्त्रीलिङ्गमेव भवति अतः कुक्कुटमयूर्यौ परन्तु यदा कुक्कुट इति अकारान्तपुल्लिङ्गपदं यदा उत्तरपदमस्ति तदा समस्तपदस्य लिङ्गं तदेव भवेत् अतः मयूरी कुक्कुटौ इति द्विवचनपुल्लिङ्गे समस्तपदं भवति यतोहि उत्तरपदं कुक्कुट इति पुल्लिङ्गपदमस्ति उत्तरपदस्य यत् लिङ्गमस्ति तदेव समस्तपदस्य अपि लिङ्गं भवति इति एतेन सूत्रेण जानीमः
मयूरी कुक्कुटौ इमौ न तु इमे मयूरी कुक्कुटौ इमौ सत्यम् इमौ इति पुल्लिङ्गे अस्ति पुल्लिङ्गे इदं शब्दस्य उत्तरपदम् इमे इति इत्युक्ते इमे अपि च इमौ इति विशेषणमस्ति खलु मयूरी कुक्कुटौ इति विशेष्यम् अतः यद् विशेषस्य लिङ्गं वचनं तदेव अनुसरति अयम् इमौ इमे प्रथमः इयम् इमे इमाः स्त्रीलिङ्गे इमाः अस्तु समीचीनम् इति पर्वलिङ्गद्वन्द्वतत्पुरुषयोः इति अत्र साक्षात् उक्तमस्ति समाहारद्वन्द्वे सनपुंसकम् इत्यस्य प्रसङ्गः केवलम् इतरेतरे द्वन्द्वे एव अस्य सूत्रस्य ग्रहणम् अन्ततो गत्वा भवति यद्यपि सूत्रे न उक्तं केवलं द्वन्द्वतत्पुरुषयोः इति उक्तं खलु समाहारद्विगु अस्ति चेत् समाहार द्विगु अथवा समाहारद्वन्द्व अस्ति चेत् स नपुंसकलिङ्गं पदं भवति यत्किमपि उत्तरपदं भवतु परन्तु यदा अन्ये ये द्वन्द्वसमासाः सन्ति तत्र तु उत्तरलिङ्गम् अनुसृत्य संस्कृतस्य लिङ्गं समीचीनं तर्हि इदानीम् अग्रिमं सूत्रमस्ति रात्राह्नाः पुंसि इति सूत्रं भगिनी प्रश्नः तत्र परवत् लिङ्गम् इति तत्र समस्तपदमस्ति किल तत्र परस्य लिङ्गं यत् लिङ्गम् इति उक्तं परलिङ्गं किमर्थं तत्र समासः नास्ति परवत् किमर्थम् अस्ति तत्र किं पुनः वदतु परवत् लिङ्गम् इति उक्तं किल तत्पुरुषयोः लिङ्गं परवत् भवति सत्यं परन्तु सूत्रार्थः परस्य यत् लिङ्गम् इति उक्तं षष्ठी सम्बन्धषष्ठी अस्ति तत्र परन्तु परवत् इति कथं भवति तत्र समासः अस्ति वा परवत् इति शब्दः तत्र किं वति प्रत्ययः अस्ति रामः कृष्णवत् कार्यं करोति इति वदामः खलु कृष्णवत् परस्य परवत् इति तत्र पर इति शब्दः तद्धितप्रत्ययः अस्ति सत्यं परवत् तत् समासः नास्ति प्रायः समासः नास्ति भगिनि तद्धितान्तः अस्ति समासः नास्ति परवत् प्लस् लिङ्गं परवल्लिङ्गम् अस्तु इति सन्धिः तत्र समासः नास्ति केवलं तद्धितान्तप्रत्ययः तत्र द्वन्द्वतत्पुरुषयोः लिङ्गं परवत् भवति परवत् इत्युक्ते उत्तरशब्दवत् भवति इत्यर्थः तत्तु अवगतं परशब्दवत् भवति अस्तु तर्हि इदानीं रात्राह्नाः पुंसि इति सूत्रार्थः कः वक्तुमिच्छति भवती एव वदतु अस्तु प्रयत्नं करोमि तत्र तु रात्राह्नाः पुंसि इति सूत्रमस्ति रात्राह्नाः इति तु तत्र षष्ठीविभक्त्यमस्ति वा तत्र तु रात्राह्नाः इति षष्ठीविभक्त्यमस्ति वा रात्राह्नाः इति तु न स्मरामि प्रथमा विभक्ति ओके तत्र पुंस ओके क्षम्यतां प्रथमा विभक्त्यमस्ति क्षम्यतां तत्र तु रात्राह्नाः रात्रि श्रूयते वा भगिनी ध्वनिः श्रूयते वा रात्राह्नाः रात्रि रात्र अहन् अपि च अह शब्दः त्रयः शब्दाः सन्ति तत्र तु पुनः वदतु शब्दाः के रात्र अहन् अह तत्र तु समाहारद्वन्द्वः इति न प्रायः रात्रस्य अहं च न सूत्रे तु समाहारस्य विषये न उक्तं सूत्रे तु न उक्तं वा अस्तु परन्तु भवति किल तत्र रात्राह्नाः न सूत्रे तु द्वन्द्वतत्पुरुषः इति उक्तम् अतः द्वन्द्वसमासे तत्पुरुषसमासे द्वन्द्व इत्युक्ते समाहारः भवतु दिगु इतरेतर वा भवतु यत्किमपि भवतु नाम अस्तु तत्र पुंसि इत्युक्ते पुंलिङ्गः विधीयते तत्र प्रथमा रात्राह्नाः प्रथमा विभक्त्यामस्ति तत्र तु विधीयं पुंसि इत्युक्ते तत्र पुंलिङ्गः
विद्यमानः अस्ति एतेषां यदि तत् उत्तरपदे एते शब्दाः सन्ति तत्र तु यदि समासे एते शब्दाः यदि उत्तरपदे सन्ति तर्हि तत्र यद्यपि तत्र नपुंसकलिङ्गं यदि प्राप्नुमः स्त्री रात्र इति शब्दः अस्ति अहन् इत्यपि शब्दः अहन् इति नपुंसकलिङ्गः अस्ति तेषां यदि उत्तरपदे अस्ति द्वन्द्वतत्पुरुषयोः परवलिङ्गं द्वन्द्वतत्पुरुषयोः इति सूत्रेण तत्र तेषां विधानं भवति परन्तु तत्र यदि एते शब्दाः उत्तरपदे अस्ति तत्र पुंलिङ्गः एव भवति समासः इति सूत्रार्थः अस्ति किमस्ति तदेव अस्ति उदाहरणमस्ति तत्र तु द्विरात्रं क्षम्यतां तत्र परन्तु अत्र केवलम् एकमेव उदाहरणं स्वीकृत्य वदतु अहोरात्रः क्षम्यताम् अहोरात्रः इति अस्ति रात्रः रात्रिशब्दः रात्रिरात्रः भिन्नः अस्ति वा भगिनि तत्र रात्रिशब्दः अस्ति वा रात्र इति भिन्नः शब्दः अस्ति किल न भिन्नः न समानः शब्दः अत्र अहोरात्रः इत्यस्य विग्रहवाक्यं किम् अहोरात्रि अहः रात्रिः इति भवति वा तत्र अहोरात्रि अत्र कीदृशसमासः प्रथमतया वदतु तत्पुरुषसमासः अस्ति रात्रिशब्दस्य तत्र तु तत्पुरुषसमासः अस्ति तत्पुरुषसमासः नास्ति तत्पुरुषः इत्युक्ते कीदृशतत्पुरुषः अहोरात्रि द्वन्द्वसमासः विग्रहवाक्यं किम् अस्ति अत्र अहश्च रात्रिश्च अहश्च रात्रिश्च इति वदति चेत् कीदृशसमासः अहश्च रात्रिश्च अनयोः समाहारः अहश्च रात्रिश्च अनयोः समाहारः इति कृत्वा समाहारद्वन्द्वः खलु अत्र इतरेतरद्वन्द्वः अस्ति चेत् समस्तपदं किं भवति अहोरात्रौ इति अहोरात्रौ इति वा रात्रि तत्र स्त्रीलिङ्गशब्दः रात्र्यौ मतिः इत्युक्ते न इत्युक्ते अत्र न इत्युक्ते अत्र समस्तपदस्य प्रातिपदिकं किम् इति प्रथमतया निर्णेतव्यम् अस्माभिः इतरेतरद्वन्द्वः अस्ति चेत् समस्तपदस्य प्रातिपदिकं किम् इति प्रश्नः जायते रात्रः इति रात्र इति प्रातिपदिकं भवति खलु अहोरात्र इति वा रात्र इति एव प्रातिपदिकं खलु रात्र इति प्रातिपदिकं तर्हि किं स्त्रीप्रत्ययः वा अनन्तरं रात्रिः इति शब्दः तत्र रात्रशब्दात् स्त्रीप्रत्ययः विद्यते खलु आमां रात्रिशब्दः मूलतया एव स्त्रीलिङ्गे अस्ति खलु अथवा तत्र स्त्रीप्रत्ययः विद्यते वा तत्तु द्रष्टव्यं परन्तु रात्रिशब्दः स्त्रीलिङ्गशब्दः तर्हि रात्रिः रात्री इति भवति वा तर्हि इदानीं तत्र भवता उक्तम् अहोरात्र इति प्रातिपदिकम् इति उक्तं खलु तथा एव अहं चिन्तितवान् समासान्तप्रत्ययस्य विधानात् अनन्तरम् अहोरात्र भवति खलु समासान्तप्रत्ययस्य विधानानन्तरं अहोरात्र इति भवति सत्यम् अहोरात्र इति प्रातिपदिकम् अस्ति चेत् इतरेतरद्वन्द्वे अहोरात्रौ इति भवति इत्युक्ते तत्र इदानीम् इतरेतरद्वन्द्वः अस्ति चेत् कथम् अस्ति इति वयम् एकवारं चिन्तयामः तत् इदानीं पार्श्वे स्थापयामः इदानीम् अत्र समाहारद्वन्द्वः अस्ति चेत् कथम् अस्ति इति एकवारं वदतु
भगिनी क्षम्यताम् अहं कल्पद्रुमे दृष्टवती रात्र अपि पदमस्ति रात्र इति पदमस्ति सम्यक्तया न श्रूयते भगिनि किञ्चित् उच्चैः वदतु अस्तु रात्र इति पदमस्ति नपुंसकलिङ्गे कल्पद्रुमे न रात्रिशब्दः एव रात्र इति पदं नास्ति रात्रिशब्दात् समासान्तप्रत्ययः तत्र विधीयते रात्रिशब्दस्य समासान्तप्रत्ययः विधीयते समासान्तप्रत्ययः कोऽपि वदतु केन सूत्रेण भवति समासान्तप्रत्ययः अहः सर्वैकदेशसङ्ख्यातपुण्याच्च रात्रेः अह इति शब्दः पुनः वदतु अह सर्वैकदेशसङ्ख्यातपुण्याच्च रात्रेः इत्यत्र कदा तत्र समासान्तप्रत्ययः कः अच् प्रत्ययः भगिनि टच् नास्ति अच् अस्ति न परन्तु तत्र अच् प्रत्ययः कदा भवति अहन् शब्दः पूर्वपदे अस्ति अनन्तरम् उत्तरपदं रात्रिशब्दः अस्ति चेत् तदानीम् अच् इति समासान्तप्रत्ययः भवति अतः अहोरात्रियोगः अच् इति अस्ति खलु तदनन्तरं तत्र किं यस्येति च इत्यनेन रात्रि इत्यस्य ईकारस्य लोपः अहोरात्रयोगः अहोरात्र इति प्रातिपदिकम् अहोरात्र इति प्रातिपदिकं तदानीं तत्र इतरेतर द्वन्द्वः इति चेत् अहोरात्रौ इति एव भवेत् तर्हि इदानीं तत्र इदानीम् अस्माकं समासः तु अहोरात्रः इति अस्ति तत्र तु समाहारद्वन्द्वे तु नपुंसकलिङ्गं भवति तत्र तु परवलिङ्गं द्वन्द्व तत्पुरुषयोः इति कारणेन तत्र नपुंसकलिङ्गं विहितं भवति तस्मात् अनन्तरं एकक्षणं परवलिङ्गद्वन्द्वतत्पुरुषयोः इत्यनेन नपुंसकलिङ्गता विधीयते वा क्षम्यतां तत्र परवत् यत् लिङ्गमस्ति तद् भवति रात्रशब्दः तु नपुंसकलिङ्गे अस्ति कथं नपुंसकलिङ्गे अस्ति स्त्रीलिङ्गशब्दः किल रात्रि इति स्त्रीलिङ्गशब्दः अतः तत्र अहोरात्रि इति स्त्रीलिङ्गशब्दः भवति तस्मात् अनन्तरं रात्रान्हा पुंसि इति सूत्रेण तत्र पुल्लिङ्गः पुंसि विधानं भवति अतः अहोरात्रः इति भवति समीचीनं तर्हि इदानीं तत्र स्वनपुंसकम् इत्यस्य का गतिः समाहारद्वन्द्वः इति उक्तं स्वनपुंसकम् इत्यस्य का गतिः अस्तु वदामि भगिनि तत्र अपवादः तत्र परिभाषायाः प्रवर्तनम् अस्ति तत्र अस्तु अहोरात्रि इति प्रथमं भवति तस्मात् परवलिङ्गं द्वन्द्व तत्पुरुषयोः स्त्रीलिङ्गविधानं भवति तस्मात् अनन्तरं सनपुंसकम् इति सूत्रेण तत्र परवलिङ्गं द्वन्द्व तत्पुरुषयोः इत्यस्य अपवादसूत्रमस्ति तत्र नपुंसकविधानं भवति अहोरात्रम् इति भवति पुरस्ताद् अपवादाः अनन्तरान् विधिं बाधन्ते न उत्तरान् इति परिभाषया तत्र सनपुंसकं परवलिङ्गं द्वन्द्व तत्पुरुषयोः इत्यस्य सूत्रस्य एव अपवादपूर्वसूत्रमस्ति तेन कारणेन नपुंसकविधानं भवति अधुना तत्र अहोरात्रम् इति अत्र भवति तत्र सूत्रद्वयस्य प्रवृत्तिः अस्ति सनपुंसकं रात्रान्ह पुंसि इति यतोहि तत्र रात्रशब्दः उत्तरपदे अस्ति अतः तत्र सनपुंसकं रात्रान्ह पुंसि द्वयोः सूत्रयोः यदि बलाबलं चिन्तनं कुर्मः तत्र तु रात्रान्ह पुंसि इति परसूत्रमस्ति सनपुंसकम् इति पूर्वसूत्रमस्ति अतः तत्र विप्रतिषेधे परं कार्यम् इत्यनेन तत्र रात्रान्ह पुंसि इत्यस्य सूत्रस्य एव प्रवृत्तिः जायमानः अस्ति इति कारणात् अहोरात्रः इत्येव सूत्रम् इत्येव अन्तिमरूपं भवति इति चिन्तयामि आम् अत्र इतोपि किञ्चित् किं वक्तव्यम् इति चेत् प्रथमतया भवती उक्तवती तत्र सनपुंसकम् इति अपवादसूत्रमस्ति परवलिङ्गद्वन्द्व तत्पुरुषयोः इति उक्त्वा
पुरस्ताद् अपवादाः अनन्तरान् विधीन् बाधन्ते नोत्तरान् इति उक्त्वा तदनन्तरं वक्तव्यं यत् सनपुंसकम् इति सूत्रं रात्रान्नः पुंसि इत्यस्य अपवादः नास्ति, यतोहि तत् सूत्रम् उत्तरम् अस्ति। सनपुंसकम् इत्यस्य साक्षात् अनन्तरं परवलिङ्गद्वन्द्व तत्पुरुषयोः इति सूत्रम् अस्ति इति कृत्वा तत् सूत्रमेव बाधते। सनपुंसकम् इति सूत्रं तस्य अनन्तरम् उत्तरसूत्रम् अस्ति रात्रान्नः पुंसि इति तत् सूत्रं न बाधते इति। इदानीं तत्र सनपुंसकम् अनन्तरं रात्रान्नः पुंसि इति द्वयोः सूत्रयोः अपि युगपत् प्रसक्तिः अस्ति अत्र अहोरात्र इति प्रसङ्गे। तदानीं बलाबलचिन्तनं वयं कुर्मः चेत् इदानीं प्रदर्शनीयं यत् द्वयोः अन्यत्र अन्यत्र लब्धवकाशः अस्ति इति प्रदर्शनीयं। तत् कथम्? अस्तु, सनपुंसकम् इति सूत्रं तु द्विगुसमास द्वन्द्वसमासयोः कार्यं कर्तुम् अर्हति, अतः तत्र द्विगुसमासे अपि तत्र तस्य कार्यं भवति इति एकं दलमस्ति। रात्रान्नः पुंसि तु रात्र अह्न अह शब्दः इति त्रिषु अपि कार्यम् इति उत्तरपदे तत्रापि। भगिनी द्विगुसमासे तस्य प्रसक्तिः प्राप्तिः अस्ति इति कृत्वा अन्यत्र लब्धवकाशः इति वक्तुं न शक्यते। न, क्षम्यतां, तत्र तु द्वन्द्वस्यैव तत्र कार्यं वक्तव्यं किल तत्र। अस्तु, समाहारद्वन्द्वे एव कार्यं कर्तुम् अर्हति, अतः तत्र एकस्मिन् स्थले एव तत्र कार्यं भवितुम् अर्हति किल तत्र समाहारद्वन्द्वे। एकम् उदाहरणं वक्तव्यं तावदेव। अस्तु, उदाहरणं तत्र किमस्ति, तत्र दन्तोष्टमिति तत्र उदाहरणमस्ति। तत् भवत्याः उदाहरणं दन्ताः च ओष्ठाः च इति दन्तोष्टाः इति भवति, परन्तु तत्र समाहारः भूत्वा दन्तोष्टं नपुंसकलिङ्गं भवति इति उदाहरणं तु तत्र अस्ति। दन्तोष्टम् इति समाहारद्वन्द्वः। परन्तु अन्यत्र लब्धवकाशः कुत्र, एकस्मिन् स्थले एव तत्र कार्यं भवति किल, तत्र अन्यत्र लब्धवकाशः कुत्र भवति न भवति न। अन्यत्र लब्धवकाशः इत्युक्ते अत्र रात्रान्नः पुंसि इति रात्रिशब्दः उत्तरपदे यत्र भवति तादृशस्थलं विहाय अन्यत्र लब्धवकाशः अस्ति वा न वा? अस्ति। अस्तु, अस्तु, सर्वेषु तत्र अस्ति, अवगतं। रात्रिशब्दं विहाय अन्यत्र रात्रान्नः पुंसि इत्यस्य अन्यत्र लब्धवकाशः अस्ति वा? रात्रान्नः पुंसि तु तत्र तु द्वन्द्वसमासः अस्ति। रात्रि अह्न अह त्रिषु अपि भवति न, तत्र तु अन्यत्र लब्धवकाशः। रात्रिशब्दः अह्नः अपि च अह शब्दः अहन् शब्दः अह शब्दः तेषाम् अपि तत्र भवति किल, तत्र उत्तरपदे तत्तु अन्यत्र लब्धवकाशः नास्ति। इत्युक्ते अन्यत्र लब्धवकाशः इत्युक्ते समाहारद्वन्द्वं विहाय अन्यत्र लब्धवकाशः अस्ति इति वक्तव्यम्। समाहारद्वन्द्वं त्यक्त्वा समाहारद्वन्द्वं त्यक्त्वा कुत्र भवितुम् अर्हति? संख्यापूर्वः अन्य कोऽपि समाहारद्वन्द्वं त्यक्त्वा अन्यत्र कुत्र भवितुम् अर्हति? पूर्वरात्रः इत्यत्र भवितुम् अर्हति, अथवा इदानीम् अत्र अहोरात्र इति इतरेतरे द्वन्द्वः अस्ति चेत् तत्रापि भवितुम् अर्हति खलु? अस्तु, आं सत्यम्। इति द्वयोः अन्यत्र अन्यत्र लब्धवकाशः अस्ति इति कृत्वा विप्रतिषेधे परं कार्यम् इत्यनेन रात्रान्नः पुंसि इति परसूत्रम् इति कृत्वा तस्य प्राप्तिः इत्यतः अहोरात्रः इति समासः पुल्लिङ्गे भवति, यतोहि रात्रान्नः पुंसि इत्यनेन पुंस्त्वं विधीयते। अस्तु अस्तु, तर्हि इदानीं क्षम्यतां भगिनि, पूर्वरात्रः अपि समाहार तत्र तु द्वन्द्वसमासः नास्ति वा? तत्र पूर्वरात्र इति द्वन्द्वसमासः एव नास्ति खलु। पूर्वरात्र इत्यत्र कीदृशसमासः? कर्मधारयः अस्ति वा?
रात्रेः एकदेशः खलु पूर्वभागे एकदेशी भागः विग्रहवाक्यं किम् रात्रेः पूर्वभागं रात्रेः पूर्वः रात्रेः पूर्वं रात्रेः पूर्वम् इति वदामः चेत् तत्र पूर्वरात्रः इति षष्ठीसमासस्य अपवादभूतसूत्रम् अस्ति सूत्रस्य सूत्रं किम् तत्र पूर्वापराधरोत्तर एकदेशी एकाधिकरणे उत्तमम् उत्तमम् इति अस्ति सत्यम् अस्तु तर्हि तत्र अत्र पूर्वशब्दः पूर्वरात्र इति शब्दः पूर्वरात्र रात्रेः पूर्वम् इति तत्र पूर्वशब्दस्य पूर्वनिपातः अतः पूर्वरात्रि इति अस्ति तदानीम् अत्र किं भवति पूर्वरात्रि इति तत्र समासान्तप्रत्ययः पुनः विधीयते इति कृत्वा पूर्वरात्र इति प्रातिपदिकं लभ्यते इदानीं समस्तपदस्य लिङ्गं किं भवति पूर्वरात्रः परवलिङ्गं द्वन्द्वतत्पुरुषयोः तत्पुरुषसमासः इत्यस्मात् कारणात् तत्पुरुषसमासः इत्यतः परवलिङ्गद्वन्द्वतत्पुरुषयोः इत्यनेन स्त्रीलिङ्गे समासः भवेत् तदानीम् इतर तत्प्रपाद्य रात्रान्नः पुंसि वा तत्प्रपाद्य रात्रान्नः पुंसि इति सूत्रेण पुंस्त्वं विधीयते इति कृत्वा पूर्वरात्रः इति समासः यतोहि रात्रान्नः पुंसि अपि च परवलिङ्गद्वन्द्वतत्पुरुषयोः अनयोः कः सम्बन्धः सीमा भगिनी भवत्याः ध्वनिः बहु मन्दमस्ति किमपि न श्रूयते अस्तु भगिनि अहं दूरवाणी आगच्छामि अन्यत्र परत्वम् इति वक्तव्यं वा परशास्त्रं बलवत् इति वा मम एकः सन्देहः अस्ति भगिनि इदानीं तु अहन् एवं रात्रिशब्दं स्वीकृत्य पुनः अहन् शब्दं स्वीकृत्य अह शब्दं स्वीकृत्य प्रत्येकस्य शब्दस्य एवं चिन्तनीयमस्ति खलु आमां प्रत्येकं शब्दस्य कृते चिन्तनीयम् अत्र अन्यत्र लब्धवकाशः कुत्र अस्ति इति एकवारं प्रतिपादयतु द्वयोः अन्यत्र लब्धवकाशः कुत्र अस्ति इति प्रतिपादयतु अस्तु अत्र परवलिङ्गं द्वन्द्वतत्पुरुषः इत्युक्ते सामान्यं सर्वत्र इत्युक्ते बहुत्र भवति इति कृत्वा इदानीं इदानीम् अस्तु ग्रामं गतः इत्यत्र ग्रामगतः इति तत्र गतः पुल्लिङ्गे अस्ति इति परवलिङ्गं द्वन्द्वतत्पुरुषस्य उदाहरणं भवितुमर्हति इदानीं रात्रान्नः पुंसि इत्यत्र इदानीं द्वन्द्वस्य उदाहरणं स्वीकुर्मश्चेत् अथवा दिगु न वक्तुं शक्नुमः अहोरात्रः इति अस्ति अहोरात्रः इति शब्दे तत्र कर्मधारयसमासः अस्ति अहश्च रात्रिश्च अहोरात्रः इति इदानीम् अन्यत्र लब्धं कर्मधारयः इति उक्तवान् वा अहश्च रात्रिश्च इति कर्मधारयः वा चिन्तयामि समाहारद्वन्द्वः समाहारद्वन्द्वः वा अहश्च रात्रिश्च अनयोः समाहारः अस्तु क्षम्यताम् अत्र मम दोषः अहोरात्रः इति तर्हि अन्यत्र लब्धः अस्ति इदानीं कुत्र अस्ति इदानीं समाहारद्वन्द्वे रात्रान्नः पुंसि इत्यनेन अहोरात्रशब्दः निष्पन्नमस्ति ग्रामगत इत्यनेन तत्र परवलिङ्गद्वन्द्वतत्पुरुषः इत्यनेन
पुंस्त्वं परवलिङ्गं प्राप्तं। समाहारद्वन्द्वे पर्वलिङ्गद्वन्द्व तत्पुरुषयोः इत्यस्य प्राप्तिः नास्ति वा? अस्ति, तदपि अस्ति। तु तत् प्रबाद्ये अस्तु, तर्हि भिन्नं वक्तव्यमस्ति। भिन्नम् उदाहरणं स्वीकरणीयम् अस्ति। यत्र तु पर्वलिङ्गं द्वन्द्वतत्पुरुषयोः सर्वेषाम् अस्ति भवति इति भाति। द्वन्द्वतत्पुरुषयोः द्वयोः भवति। अस्ति, क्षम्यतां। द्विगुः इत्यस्य अपि तत्पुरुषसमासः तत्पुरुषसंज्ञा अस्ति इति कृत्वा, द्विगुः इत्यस्य अपि तत्पुरुषसंज्ञा अस्ति इति कृत्वा द्वन्द्वतत्पुरुषयोः इति वयं वदामः चेत् तदानीं द्वन्द्वसमासे, द्विगुसमासे, तत्पुरुषसमासे सर्वत्र प्रसङ्गः अस्ति। खलु? इति कृत्वा अत्र अन्यत्र लब्धवकाशः प्रदर्शयितुं शक्यते वा? यत्र यत्र रात्राह्नः पुंसि इति आयाति तत्र तत्र क्षम्यतां किम्? न, यत्र यत्र रात्राह्नः पुंसि इति आयाति तत्र सर्वत्र पर्वलिङ्गद्वन्द्व तत्पुरुषयोः इति आयाति वा न वा? न श्रूयते महोदय। मम लैन् मध्ये वा भवतां लैन् मध्ये वा न जाने। मम पार्श्वे एव, यतोहि तत्र अस्तु, यत्र रात्राह्नः पुंसि इति कार्यं करोति तत्र पर्वलिङ्गद्वन्द्वतत्पुरुषयोः इति सूत्रस्य प्रसक्तिः अस्ति एव। तर्हि अपवादं वक्तव्यमस्ति। आम्, अपवादः अस्ति। रात्राह्नः पुंसि इति पर्वलिङ्गद्वन्द्वतत्पुरुषयोः इत्यस्य अपवादभूतसूत्रम् खलु? एतत्तु अपवादसूत्रमस्ति, सत्यम्। एतत्तु अपवादसूत्रमस्ति। किं परसूत्रं किम्? तर्हि पूर्वरात्रः इत्यत्र किं लिङ्गं स्यात्? अपवादत्वात् तत्र पुल्लिङ्गे एव भवति इति तावदेव। रात्राह्नः पुंसि इति अपवादः अस्ति इति कृत्वा पुल्लिङ्गे भवति। अस्तु, समीचीनम्। इदानीं तत्र अन्य कोऽपि, तत्र सीमा भगिनी वदतु। पूर्वाह्नः इत्यत्र समस्तपदं किम्? अत्र पूर्वाह्नः अस्ति, अत्र तत्पुरुषसमासः अस्ति, अतः सनपुंसकम् इत्यस्य तु प्रसक्तिः न भवति, किन्तु पर्वलिङ्गं द्वन्द्वतत्पुरुषयोः अपि च रात्राह्नः पुंसि द्वयोः सूत्रयोः प्रसक्तिः अस्ति। प्रथमं पर्वलिङ्गं द्वन्द्वतत्पुरुषयोः इत्यनेन पूर्वरात्रि भवेत्, यतोहि रात्रिपदं स्त्रीलिङ्गे अस्ति, उत्तरपदमस्ति, अतः पूर्वरात्रिः इति भवेत्, किन्तु रात्राह्नः पुंसि न, अत्र पूर्वाह्नः इति पदं, पूर्वरात्रिः नास्ति, पूर्वाह्नः। क्षम्यतां, पूर्वाह्नः। अत्र अह्नः तु नपुंसकलिङ्गे अस्ति खलु भगिनि? आम्, सत्यम्। अस्तु, तर्हि परवलिङ्गं द्वन्द्वतत्पुरुषयोः इत्यनेन पूर्वाह्नः इति भवेत् खलु? आम्, समस्तपदं नपुंसकलिङ्गे भवेत्। नपुंसकलिङ्गे भवेत्, किन्तु तत् प्रबाध्य रात्राह्नः पुंसि कार्यं करोति, यतोहि रात्राह्नः पुंसि अपवादसूत्रमस्ति परवलिङ्गद्वन्द्वतत्पुरुषयोः इति सूत्रस्य। अतः यदि तत्सूत्रं कार्यं न करोति तर्हि परवलिङ्गं द्वन्द्वतत्पुरुषयोः इति सूत्रं कार्यं करोति, तर्हि रात्राह्नः पुंसि इत्यस्य प्रयोजनं
न भवति तद् मास्तु इति कृत्वा रात्राह्नः पुंसि इति सूत्रं कार्यं करोति तेन पदस्य पुल्लिङ्गं भवति अतः नपुंसकलिङ्गं प्रबाध्य पूर्व अह्नः पुल्लिङ्गे समस्तपदं भवति इति सम्यक् विग्रहवाक्यं जानाति वा कीदृशसमासः तत्पुरुषसमासे कीदृशसमासः एकदेशीसमासः यथा पूर्वरात्र अहं चिन्तयामि अह्नः इति तत्र षष्ठी न जाने अह्नः पूर्वम् इति भवेत् सम्यक् अह्नः पूर्वम् अस्तु समीचीनम् इदानीम् अग्रिममस्ति द्वहः इति कः वदति विनय महोदय वदति वा का वक्तुमिच्छति भगिनी अत्र किम् अस्ति दकार यकार किं तर्हि सङ्ख्यापूर्वं किं नास्ति अत्र रात्रस्य ओके रात्रस्य कृते एव क्लिबमस्ति क्षम्यतां द्विगुसमासः अत्र द्विगुसमासः अस्ति विग्रहवाक्यं किम् अस्ति द्विगुसमासे अह्नः अक्ष्मयोः समाहारः द्वयोः रात्र्योः अहोः द्वयोः अह्नोः समाहारः समाहारः अस्ति चेत् तथा भवति खलु यदि समाहारद्विगु नास्ति चेत् तर्हि द्वि अह्ने इति वक्तुं शक्नुमः न वा भगिनि समाहारद्वन्द्वः नास्ति चेत् किं तत्र कीदृशद्वहुः द्विगुः यथा तत्र किम् अहानि इति भवति खलु इति तथा किमपि भवेत् प्रवेशः मास्तु न एकं सामान्यम् उदाहरणं वदतु यत्र सामान्यद्विगुसमासस्य एकम् उदाहरणं वदतु कोऽपि पञ्चानां वा पात्राणां समाहारः पञ्चानां पात्राणां समाहारः पञ्चपात्रं तर्हि द्विगुः अस्ति चेत् समाहारद्विगुः एव भवति इति खलु द्विगुः अस्ति चेत् समाहारद्विगुः एव भवति इति न तत्र त्रिप्रकारकाः सन्ति खलु द्विगुः तत्र तदितार्थद्विगुः उत्तरपदद्विगुः अनन्तरं समाहारद्विगुः सामान्येन समाहारद्विगुः एव भवति कदाचित् उत्तरपदद्विगुः भवति यथा तत्र पञ्चगावः धनं यस्य सः पञ्चगावधनः इति उत्तरपदद्विगुः तदितार्थद्विगुः षण्णां मातॄणाम् अपत्यं षाण्मातुरः इति तदितार्थद्विगुः इति त्रिप्रकारिका अथवा त्रिप्रकारकः तर्हि अत्र तु समाहारद्विगुः अस्ति समाहारद्विगुः एव तर्हि पुनः एकवारं द्वयोः अह्नोः समाहार इति भवति वा आम् सत्यं द्वयोः अह्नोः समाहारः समासस्य लिङ्गं किम् तत्र प्रक्रिया बहु विस्तृता अस्ति इति कृत्वा तत्र न गच्छामः अस्माकं करपत्रे अस्ति तत्पुरुषसमासः सामान्यतत्पुरुषसमासः इत्यत्र प्रक्रिया सम्पूर्णतया निरूपिता तत्र गत्वा द्रष्टुं शक्नुवन्ति बहूनि सोपानानि सन्ति परन्तु समासस्य लिङ्गं किम् इति इदानीं चिन्तनं कुर्वन्तु अहं करोमि वा यः कोऽपि अन्यत् नपुंसकलिङ्गमेव अस्तु विजया भगिनी वदतु नपुंसकलिङ्गम् एव इति एकवाक्येन मा वदतु तत्र सम्पूर्णतया वदतु
कः वदति? अहं प्रयत्नं करोमि वा भगिनि? अस्तु शुभ वदतु शुभदा भगिनी, किम् अस्ति पुष्पा भगिनी? I can't find this Karpatra. I'm trying to find this Karpatra. I can't. कोऽपि प्रेषयतु तत्र चाट् मध्ये। अस्तु भगिनी शुभदा भगिनी, प्रयत्नं करोमि। अत्र द्विगुसमासः भवति इति अस्माभिः दृष्टं। तर्हि सनपुंसकम् इत्यनेन तस्य नपुंसकलिङ्गं स्यात्। तत्तु परवलिङ्गं द्वन्द्वतत्पुरुषयोः इत्यस्य अपवादः इति कृत्वा सनपुंसकम् इत्यनेन तस्य नपुंसकलिङ्गम् एव स्यात्। परन्तु सनपुंसकम् इति पुरस्तादपवादः अस्ति। तत्तु केवलं परवल्लिङ्गं द्वन्द्वतत्पुरुषयोः इति सूत्रं साक्षात् अनन्तरं सूत्रम् एव बाधते। तस्मात् उत्तरं सूत्रमस्ति रात्रान् हाहाः पुंसि। तत् सूत्रं तु सनपुंसकम् इति सूत्रं न बाधते। तत्र द्वयोः सूत्रयोः प्रसक्तिः अधुना सनपुंसकम् अपि च रात्रान् हाहाः पुंसि। तर्हि द्वयोः अन्यत्र अवकाशः लब्धावकाशः अस्ति, तदपि अस्माभिः दृष्टः। इति कृत्वा परत्वात् रात्रान् हाहाः पुंसि इत्यनेन द्वयः इत्यस्य पुल्लिङ्गं भवेत्। उत्तमम् इत्येव अस्ति। सम्यक् वा? सम्यक् बहु सम्यक्। अस्तु, तर्हि इदानीम् अस्माकम् अग्रिमम् उदाहरणं किमस्ति? ओ मया म्यूट् कृतं वा? क्षम्यतां विनय महोदय, तत्र ध्वनिः आसीत् इति कृत्वा मया म्यूट् कृतम्। इदानीम् अन्म्यूट् करोमि। अस्तु, भवान् एव अग्रिमं करोतु। द्विरात्रम् इति भवान् कर्तुम् इच्छति वा विनय महोदय? विनय महोदय इदानीं वक्तुं शक्यते वा? अन्म्यूट् कृतम्। अस्तु, अरुणा भगिनी वक्तुम् इच्छति वा द्विरात्रम्? प्रयत्नं करोमि भगिनि। द्विरात्रम् इति रात्रद्वयम् इति विग्रहवाक्यं भगिनि। द्वयं द्विरात्रं विग्रहवाक्यं सम्यक् अस्ति वा भगिनि? द्वयोः रात्र्योः समाहारः। द्वयोः रात्र्योः समाहारः कीदृशसमासः? प्रथमं स नपुन् समाहारद्विगुः। समाहारद्विगुः पूर्वपदं संख्या अस्ति चेत् प्रायेण समाहारद्विगुः। समाहारद्विगुः। अत्र प्रथमं द्विरात्रम् इति नपुंसकलिङ्गे रूपमस्ति। स नपुंसकम् इति सूत्रेण समाहारे द्विगु द्वन्द्वश्च नपुंसकं स्यात् इति कार्यं कर्तुं शक्यते। अन्यसूत्रमस्ति पर्वलिङ्गं द्वन्द्वतत्पुरुषयोः। तत् सूत्रं वदति परस्य यङ्लिङ्गं तद् भवति द्वन्द्वस्य तत्पुरुषस्य। अत्र केवलं द्वन्द्वसमासः अस्ति चेत् एव पर्वलिङ्गम् उत्तरपदस्य लिङ्गं भवति। रात्र द्विगु अस्ति चेदपि भवति, यतोहि तत्पुरुषः तत्र सूत्रम् इदानीं वदामि। अत्र द्विगुश्च इति सूत्रमस्ति। द्विगुश्च इत्यनेन द्विगुसमासः अपि तत्पुरुषः भवति, तस्यापि तत्पुरुषः इति संज्ञा भवति। द्विगुश्च समासः तत्पुरुषसंज्ञकः भवति इत्यतः अत्र इत्यस्य प्रसङ्गः भवति। रात्र
अत्र कति सूत्राणां प्रसक्तिः अत्र कति सूत्राणां प्रसक्तिः इति वदतु एकवारं सनपुंसकं पर्वलिङ्गं द्वन्द्वतत्पुरुषयोः द्वे सूत्रद्वयम् अस्ति इति केवलं सूत्रद्वयं वा देवाः उत्तरपदं रात्रि इति अस्ति खलु रात्र अहम् अपि अस्ति अहं मन्ये सनपुंसकम् इति सूत्रं पर्वलिङ्गं द्वन्द्वतत्पुरुषयोः एव बाधितं करोति न तु रात्रान्नाहाः इति सूत्रम् अतः पुंलिङ्गं भवति भगिनि सनपुंसकम् इत्यनेन न बाधते इति कृत्वा सनपुंसकम् इत्यनेन नपुंसकं भवति इति उक्तवती खलु इति वक्तुम् इच्छति वा तदेव प्रथमम् अहं मन्ये भगिनि तर्हि नपुंसकलिङ्गम् इदानीं भवती उक्तवती सनपुंसकम् इति सूत्रं रात्रान्नः पुंसि इत्यस्य बाधकं नास्ति इति उक्तवती तर्हि तत् कथं वदामः बाधकम् अस्ति वा न वा इति कथं वयं चिन्तितवन्तः संख्या पूर्वं रात्रं बलीयम् इति अत्र रात्रान्न वदति तदेव कार्यं कर्तुं शक्यते इति तु अन्ततो गत्वा उत्तरं किम् इति भवती उक्तवती परन्तु तत्र क्रमेण चिन्तनं किञ्चित् इतोपि वक्तव्यं प्रथमं सन्नपुंसकम् इति सूत्रेण नपुंसकलिङ्गं भवितुम् अर्हति अन्यत् सूत्रमस्ति पर्वलिङ्गं द्वन्द्वतत्पुरुषयोः अत्र कार्यमपि अस्ति परन्तु सनपुंसकम् इति पुरस्तात् अपवादः अनन्तरविधीन् बाधन्ते न उत्तराणि तेन बाधितं भवति रात्र सूत्रे पुंलिङ्ग रात्राः उत्तरपदम् अस्ति चेत् पुंलिङ्गं भवितुम् अर्हति तत् सूत्रं सनपुंसकम् इति सूत्रं न बाध्यते केवलं पुरस्थ अपवाद अन्तराविधीनि एव बाध्यते तर्हि इदानीं द्वयोः का गतिः द्वयोः का गतिः बलाबलं चिन्तनीयं वा भगिनि सम्यक् सनपुंसकम् इति सूत्रं रात्रान्नः पुंसि इति सूत्रं न बाधते तस्य अपवादः नास्ति इत्यर्थः सनपुंसकम् इति सूत्रं केवलं पर्वलिङ्गद्वन्द्वतत्पुरुषयोः इत्यस्य एव अपवादः न तु रात्रान्नः पुंसि इत्यस्य अपवादः तर्हि इदानीं तयोः का गतिः अपवादः नास्ति इति उक्तं तर्हि अत्र इदानीमेव उक्तवती खलु बलाबलचिन्तनमिति बलाबलचिन्तनं करोतु रात्र अन्नः इति सूत्रं बलेयम् इति अहं मन्ये परसूत्रमस्ति परसूत्रं कारणात् बलवत् भवति तदेव कार्यं करोति सम्यक् सम्यक् इति तदेव कार्यं कर्तुम् अर्हति रात्रान्नः पुंसि इति कार्यं कर्तुम् अर्हति रात्रान्नः पुंसि इति कार्यं करोति चेत् समस्तपदस्य लिङ्गं किम् किं भगिनि रात्रान्नः पुंसि इति कार्यं करोति चेत् समस्तपदस्य लिङ्गं किम् अन्नः भवति न रात्रान्नः पुंसि इत्यनेन कीदृशलिङ्गं विधीयते पुंलिङ्गमेव विधीयते भगिनि पुल्लिङ्गं विधीयते तर्हि द्विरात्रः इति समासः स्यात् परन्तु समासपदं द्विरात्रम् इति अस्ति तर्हि तत्र अन्यत् किमपि वक्तव्यं किं वदामः तत्र एकं वार्तिकमिव अस्ति खलु यद्भवती पूर्वं पठितवती संख्यापूर्वं रात्रं क्लीबम् इति रात्रान्नः पुंसि इति सूत्रमपि प्रबाद्य तत्र तेन वार्तिकेन संख्यापूर्वम् अस्ति चेत् उत्तरपदं रात्रिशब्दः अस्ति चेत् तदानीं नपुंसकलिङ्गे एव भवति इति कृत्वा
द्विरात्रम् इति समासः। अत्र संख्यापूर्वरात्रमिति परिभाषासूत्रेण वस्तुतः वार्तिकमपि नास्ति तत्र लिङ्गानुशासनम् इत्यस्य वचनं लिङ्गानुशासनम् इत्यत्र एकं वचनं सम्यक् इति एवं रीत्या त्रिरात्रम् इत्यत्र कः वदति विनय महोदय वदति वा त्रिरात्रम् इत्यत्र कथं समानरीत्या वक्तव्यं पुनः केवलम् अस्माकम् अभ्यासार्थम् भगिनी अत्र शृणोति वा न ऐ वास् म्यूटेड् इदानीं श्रोतुं शक्नोमि क्षम्यतां तत्र किञ्चित् ध्वनिः आसीत् पूर्वम् इति कृत्वा म्यूट् कृतवती no I think I know the problem. See, because of the computer I'm using, because it's a much bigger words, you see, rather than the cell phone. That's the reason. So no problem. But yatra digu asti, तत्र तो द्विरात्रं भवति। यदि द्विरात्रं भवति दिगुकारणेन तर्हि त्रिरात्रमपि भवति। दिगु संख्या आधारेण द्विरात्रं भवति अपि च त्रिरात्रं भवति। भगिनी क्षम्यताम्। म्यूट् अन्म्यूट् कर्तुं न शक्तवती। अस्तु इत्युक्ते समीचीनं तत्र सरलरीत्या भवान् उक्तवान्। अहं किञ्चित् विस्तृतरूपेण श्रोतुम् इच्छामि। इत्युक्ते किं कति सूत्राणि प्रसक्तानि अपि च किं कस्य बाधकं परिभाषा का इति सर्वं श्रोतुम् इच्छामि। एकवारं झटिति वदतु। अत्र तु यदि द्विरात्रः अपि च त्रिरात्रः न भवति, द्विरात्रं भवति या द्विरात्रं भवति, तर्हि सनपुंसक सूत्र रात्र अहनः पुंसि सूत्रस्य बाधकः अस्ति, अपवादः अस्ति। तर्हि एव सनपुंसकं सूत्रं भवति। परन्तु सनपुंसक सूत्रम् अपि च रात्र अहनः पुंसि सूत्रं मध्ये कोऽपि बलाबलम् अस्ति वा न अहं न जानामि। परन्तु द्विरात्रं त्रिरात्रं तु स्पष्टतया भवति दिगुकारणेन। यत्र दिगुः अपि तत्पुरुष अस्ति, तत्पुरुष अन्तर्गतः अस्ति, परन्तु दिगुः संख्यासम्बन्धे अस्ति, तर्हि त्रिरात्रं वा द्विरात्रं भवति। अन्य कोऽपि अहं न जानामि। आधारेण अस्तु इदानीम् एकवारं शृणोतु तत्र कः वदति? विजया भगिनी वदतु, विस्तृततया वदतु। त्रिरात्रं एतदपि अत्र स नपुंसकम् इत्यस्य इत्यनेन अनन्तरम् अत्र परवलिङ्गद्वन्द्वतत्पुरुषसमासयोः इत्यनेन इत्यनयोः सूत्रयोः अत्र तयोः सूत्रयोः परवलिङ्गद्वन्द्वतत्पुरुषयोः अन्यत् स नपुंसकम् अनन्तरं रात्रान् इति सूत्रे अत्रापि त्रिरात्रम् इत्यस्य बलाबलचिन्तनं भवति। अत्र पूर्वं वयं दृष्टवन्तः त्रिरात्रम् इति। अत्र अपि द्वयोः अत्र अपवादस्वरूपेण न द्वयोः अपवादः नास्ति। अस्तु भवती अपि किञ्चित् शृणोमि। बलाबलचिन्तनं करणीयम् इति। अस्तु पुष्पा भगिनी किञ्चित् वदतु। शृणोतु भगिनि। अत्र त्रयाः रात्र्याः सम्यक् वा? न त्रयाः इति कथं? त्रयशब्दस्य का विभक्तिः स्यात्?
त्रयौ न त्रयौ त्रयाः पुल्लिङ्गपदं पुल्लिङ्गपदं तु त्रयौ वा तत्र विभक्तिः का भवेत् त्रयौ त्रयाणां न त्रयाणां रात्राणाम् इति न त्रयाणां रात्रीणां त्रयाणां रात्रीणां समाहारद्वन्द्वतत्पुरुषः तत्तु पर्वलिङ्गं द्वन्द्वतत्पुरुषयोः इत्यनेन एतद् समाहारद्वन्द्वः अस्ति समाहारद्वन्द्वः नास्ति भगिनि द्वन्द्वतत्पुरुषः अस्ति समाहारद्वन्द्वः नास्ति समाहारद्विगुः समाहारद्विगुः अस्ति रात्रान्नाः पुंसि इत्यनेन पुल्लिङ्ग वक्तुम् अर्हति परन्तु सः नपुंसकम् इत्यनेन त्रिरात्रम् एव तिष्ठति विभाषा भवती अस्माकं वर्गे एव नासीत् इत्युक्ते परिभाषायाः चिन्तनमपि भवती न कृतवती अस्माकम् अत्र करपत्रस्य नाम किम् संख्या तद् सूत्रं नागच्छति सङ्ख्ये किम् अस्ति भगिनि सङ्ख्ये न इदानीं प्रथमतया परिभाषायाः चिन्तनं करणीयम् स्थानपुंसकं कर्तुं प्रसक्तिः अस्ति परन्तु तत्तु सङ्ख्यानां कोऽपि सूत्रमस्ति एकवारं शृणोतु भगिनि अत्र उषा भगिनी वदतु अहं प्रयत्नं करोमि अस्तु मेहुल् महोदय वदतु प्रथमतया सामान्यसूत्रमस्ति परवलिङ्गं द्वन्द्वतत्पुरुषयोः इति अत्र त्रिरात्रम् इति यत् पदमस्ति तत्तु त्रयाणां रात्रीणां समाहारद्वन्द्वः अस्ति यदा सामान्यद्वन्द्वसमासः अस्ति चेत् तत्र यत् उत्तरलिङ्गम् उत्तरपदस्य लिङ्गम् अस्ति तदेव समस्तपदस्य द्वन्द्वः नास्ति महोदय द्विगुसमासः अस्ति द्विगुसमासः अस्तु तर्हि द्विगुसमासे अत्र उक्तमस्ति स नपुंसकम् इति तर्हि द्विगुसमासः अस्ति त्रयाणां रात्रीणां समाहारः अतः तर्हि स नपुंसकम् इत्यनेन अत्र नपुंसकलिङ्गं पदं भवेत् समस्तपदस्य तर्हि परन्तु अत्र उत्तरपदं रात्रि इति स्त्रीलिङ्गे अस्ति तर्हि परवलिङ्गं द्वन्द्वतत्पुरुषयोः इत्यनेन उत्तरपदस्य यत् लिङ्गं तदेव समस्तपदस्य लिङ्गं भवेत् परन्तु सनपुंसकम् इत्यनेन समाहारद्वन्द्वः अथवा द्विगुसमासः अस्ति चेत् नपुंसकलिङ्गं भवेत् अपि च एकवद्भावः अपि अस्ति तर्हि अत्र त्रिरात्रम् इति नपुंसकलिङ्गं भवति परन्तु अत्र अन्यत् अपि एकं सूत्रमस्ति रात्रान्नाः पुंसिः तर्हि तस्मिन् सूत्रे उक्तमस्ति यदा रात्रिपदम् इति उत्तरपदमस्ति चेत् समस्तपदस्य पुंवद्भावः भवति अतः त्रिरात्रः इति भवितुमर्हति परन्तु तस्यापि अपवादः तत्र वार्तिकमस्ति सङ्ख्यापूर्वं रात्रं क्लीबम् इत्यनेन तर्हि तेन त्रिरात्रम् इति पुनः नपुंसकलिङ्गे भवति क्लीबम् इति उक्तम् अत्र पुरस्तात् अपवादाः अनन्तरान् विधीन् बाधन्ते नोत्तरान् इति परिभाषायाः प्रयोगः कथमस्ति इति प्रश्ने सति अत्र सः नपुंसकम् इति सूत्रं अत्र रात्रान्नाः पुंसि इत्यस्य अपि अपवादः अस्ति वा न वा इति प्रश्नः तस्य कृते एतया परिभाषया वयं ज्ञातुं शक्नुमः अत्र सः नपुंसकम् इति रात्रान्नाः पुंसि इत्यस्य अपवादः नास्ति यतोहि सः नपुंसकम् इति सूत्रं समीपवर्तिसूत्रं नास्ति सः नपुंसकम् इत्यस्मात् सूत्रात् परसूत्रम् इत्युक्ते सन्दर्भयुक्तपरसूत्रमस्ति परवलिङ्गं द्वन्द्वतत्पुरुषयोः अतः तत्सूत्रमेव सनपुंसकम् इति सूत्रं बाधति अनन्तरं रात्रान्नाः पुंसि इति तु परसूत्रमस्ति अव्यवहितं परसूत्रं नास्ति व्यवहितं परसूत्रमस्ति अतः रात्रान्नाः पुंसिः इति सूत्रं सनपुंसकम् इति सूत्रं न बाधति अतः रात्रान्नाः पुंसि इति सूत्रेण अत्र पुंवद्भावः भवितुमर्हति न अत्र विपरीतरीत्या उक्तं सनपुंसकम् इति सूत्रं रात्रान्नाः पुंसि इति सूत्रं न बाधते इति वक्तव्यम्
सत्यं सनपुंसकम् इति न बाधते परन्तु तर्हि पुंवद्भावः भवितुम् अर्हति परन्तु तत् प्रबाद्य पुनः अत्र वार्तिकमस्ति संख्यापूर्वं रात्रं क्रीबम् इत्यनेन न अत्र पुंव महोदय क्षम्यतां पुंवद्भावः इति न वक्तव्यं पुंवद्भावः इति विषयः भिन्नः पुंस्त्वम् इति वक्तव्यं पुंवद्भावः इति विषयः तु कर्मधारयसमासे पुंवद्भावः बहुव्रीहिसमासे पुंवद्भावः इति वयं वदामः पुल्लिङ्गवत् भवति इति अत्र पुल्लिङ्गवत् इति नास्ति पुल्लिङ्गस्य विधानं पुंस्त्वं भवति अत्र अस्मिन् उदाहरणे परवलिङ्गद्वन्द्वतत्पुरुषयोः इत्यस्य प्रसक्तिः अस्ति वा इति नास्ति यतोहि द्वन्द्व अपि च तत्पुरुषयोः समासयोः प्रसङ्गे एव परवत् लिङ्गं भवति अत्र तु समाहारद्विगुसमासः अस्ति अतः सनपुंसकम् इत्यस्य एव प्रसक्तिः तदर्थमेव मया उक्तं द्विगुश्च इति सूत्रेण द्विगुसमासस्यापि तत्पुरुषसंज्ञा अस्ति इति उक्तं खलु अस्तु अस्तु द्विगुश्च इत्यनेन तदा परवलिङ्गं द्वन्द्वतत्पुरुषो इत्यनेन उत्तरपदस्य लिङ्गं भवति तस्यैव तदेव लिङ्गं समस्तपदस्य भवेत् एतेन सूत्रेण इति कृत्वा तत्र उत्सर्गसूत्रमस्ति परवलिङ्गद्वन्द्वतत्पुरुषयोः इति इदानीं पुरस्ताद् अपवादः इति कथं प्रवर्तते तर्हि अत्र रात्रिपदम् इति स्त्रीलिङ्गे अस्ति परन्तु अतः समस्तपदस्य अपि तदेव लिङ्गं भवेत् परन्तु अत्र समाहारद्विगुसमासः अस्ति त्रिरात्रम् इति अतः समाहारे द्विगुर्द्वन्द्वश्च नपुंसकं स्यात् इति सनपुंसकम् इति सूत्रस्य अर्थः अतः सनपुंसकम् इत्यनेन तत्र नपुंसकलिङ्गं भवति त्रिरात्रम् इति परन्तु तस्यापि उपरि अत्र रात्राह्नः पुंसि इति अस्ति तर्हि रात्रिशब्द इति उत्तरपदमस्ति तत्र पुंस्त्वं भवेत् रात्राह्नः पुंसि इत्यनेन परन्तु तत् प्रबाद्य अत्र संख्यापूर्वं रात्रं क्लीबम् इति अस्ति अतः नपुंसकलिङ्गं पुनः भवति त्रिरात्रम् इति वक्तव्यं समीचीनम् इति कृत्वा नपुंसकलिङ्गे अस्ति त्रिरात्रम् इति अस्तु तर्हि अन्तिम उदाहरणं गणरात्रम् इति उषा भगिनी वदतु गणरात्रं गणानां रात्राणां रात्रीणां बट् समाहारद्विगुः वा अथवा द्वन्द्व वा इति न जानामि गणानाम् एकं ग्रूप् केनापि वक्तुम् इष्यते वा अत्र कीदृशसमासः इति गणरात्रं गणस्य रात्रं षष्टिसमासः रात्रीणां गणः वा रात्रिः गणस्य रात्रिः गणस्य रात्रिः इति वा न भवति वा गणस्य रात्रिः इत्युक्ते कः अर्थः रात्रीणां गणः रात्रीणां गणः इति रात्रीणां गणः इति कीदृशसमासः that will be षष्टि तत्पुरुष षष्टि तत्पुरुषसमासः अस्ति चेत् पूर्वपदं किं भवति पूर्वपदं अत्र विशिष्टसूत्रं किमपि अस्ति वा पूर्वपदं न तथा नास्ति किं वदतु गणानां रात्रीणां समाहारः इति कीदृशसमासः गणानां रात्रीणां समाहारः द्विगुः इति मम द्विगुः एव सम्यक् समाहारद्विगुः कथं समाहारद्विगुः गणानां रात्रीणां समाहारः गणानाम् एकं नम्बर् आफ् डेस् आर् नम्बर् आफ् आर् ग्रूप् ग्रूप् इत्युक्ते गणशब्दस्य संख्या इति संज्ञा संख्या बहुगणवतुडति संख्या आम् भगिनि इत्यनेन संख्या इत्यनेन गण इति अत्र संख्या इति स्वीकुर्मः चेत् गणानां रात्रीणां समाहारः द्विगुः इति भवति गणरात्रं गणरात्रं
अत्र गणरात्रम् इति कृते सूत्राणां प्रसक्तिः तत्पुरुषसमासः इति अपि अस्ति इत्यनेन प्रथमं प्रायेण परवलिङ्गद्वन्द्वतत्पुरुषयोः इति सूत्रं प्राप्तं परवलिङ्गद्वन्द्वतत्पुरुषयोः इत्यनेन रात्रि इति उत्तरपदम् अस्ति इत्यनेन स्त्रीलिङ्गं भवति परन्तु परवलिङ्गं द्वन्द्वतत्पुरुषयोः इति सूत्रस्य अपवादः अस्ति सनपुंसकं यतोहि पुरस्तात् अपवादाः अनन्तरान् विधीन् बाधते न तु उत्तरान् इति परिभाषया परवलिङ्गं द्वन्द्वतत्पुरुषयोः इति सूत्रं बाध्यते सनपुंसकम् इति सूत्रं सनपुंसकम् इत्येव अपवादः अस्ति नपुंसकविधानं भवति सनपुंसकम् अत्र समाहारद्विगुः अस्ति इत्यनेन सनपुंसकं विधीयते परन्तु तत्र रात्रान्हाः पुंसि इति सूत्रमपि प्रसक्तं भवति अनयोः सूत्रयोः सनपुंसकम् अपि च रात्रान्हाः पुंसि इति सूत्राणां कृते वयं बलाबलचिन्तनं कुर्मः चेत् द्वयोः सूत्रयोः अपि अन्यत्र लब्धावकाशः अस्ति इत्यनेन विप्रतिषेधे परं कार्यम् इत्यनेन परसूत्रमेव बलवत् भवति परत्वात् रात्रान्हाः पुंसि इति सूत्रमेव कार्यं करोति रात्रान्हाः पुंसि इति सूत्रेण पुंस्त्वं विधीयते परन्तु संख्यापूर्वं गण इति संख्या इति स्वीकुर्मः संख्यापूर्वं रात्रं क्लीबं रात्रम् इति उत्तरपदम् अस्ति संख्यापूर्वं रात्रं क्लीबम् इति वचनेन क्लीबं नपुंसकलिङ्गम् एव स्वीकुर्मः त्रिरात्रम् इत्येव भवति नपुंसकलिङ्गमेव विधीयते गणरात्रं वा गणरात्रं त्रिरात्रं गणरात्रम् इति समासः बहु सम्यक् भगिनि समीचीनम् इति तत्र विशेषवार्ता का इति चेत् गण इत्यस्य संख्या इति संज्ञा अस्ति इति कृत्वा द्विगुसमासः सम्भवति अस्तु यदि रात्रीणां गणः इति वयं वदामः चेत् तदानीं समस्तपदं भिन्नं भवति गणरात्रम् इति समासः न भवति रात्रिशब्दस्य पूर्वनिपातः भवति खलु इति कृत्वा समस्तपदं गणरात्रम् इति समासः न लभ्यते इति कृत्वा तथा चिन्तनं क्षम्यताम् अत्र कोऽपि अन्य कोऽपि सूत्रम् उक्तं किम् अस्ति भगिनि अन्य कोऽपि बहुगणवतु डति संख्या बहुगणवतु डति संख्या इत्यत्र संख्या इति संज्ञा विद्यते येषां शब्दानां बहुशब्दः गणशब्दः वतुप्रत्यान्तः डतिप्रत्यान्तः एतेषां संख्या इति संज्ञा भवति अस्तु इति तत्र सर्वाणि उदाहरणानि अस्माभिः दृष्टानि इदानीम् अत्र यद् लिखितं तत् किञ्चित् इदानीं पठामः तत्र श्रीराममहोदय पठितुम् इच्छति वा पठामि भगिनि संशयः अस्ति पृच्छामि वा पृच्छतु तत्र रात्रान्हाः पुंसि इत्यस्मिन् रात्रि इति स्त्रीलिङ्गशब्दः अस्ति अहम् इति नपुंसकलिङ्गः अस्ति अहः इति पुल्लिङ्गशब्दः अस्ति वा नपुंसकलिङ्गः अस्ति वा अहं शब्दस्य एव अहः इति रूपम् एवं वा अहं शब्दस्य एव अहः इति रूपम् अहः तु तर्हि पुल्लिङ्ग नपुंसकलिङ्गः एव नपुंसकलिङ्गे एव अस्ति वा अहः इति अहः इति शब्दः अपि नपुंसकलिङ्गे एव अस्ति तत्र समासान्तप्रत्ययः प्राप्तः इति कृत्वा अहः इति रूपं लभ्यते यथा तत्र द्वयः इति अस्ति खलु तत्र अहः इति श्रूयते तत्र आदेशः भवति अहं शब्दस्य अह इति आदेशः इति कृत्वा अत्र अहं शब्दः एव अहः इति शब्दः अपि अहं शब्दः एव ओ एवं वा अस्तु अहः इति भिन्नः शब्दः इति मया चिन्तितम् अस्तु तत्र एकवारं तत्र भगिनि तत्र समासस्य अहोरात्रः अहश्च रात्रश्च द्वन्द्वसमासः अस्ति इति सत्यं पूर्वरात्रः इति विग्रहवाक्यं किम् अस्ति भगिनि तत्र उक्तवती रात्रेः पूर्वं तत्र तत्पुरुषसमासः अस्ति एकदेशीसमासः
एकदेशी समासः सत्यम् अस्तु पूर्वाणः अपि तत्र कीदृशसमासः एकदेशी समासः तदपि एकदेशी समासः तत्र अह्नेः पूर्वम् इति भवति वा अह्नेः पूर्वम् अह्नेन अह्नः पूर्वं षष्ट्यन्तपदं पूर्वं द्विरात्रं तु द्वयोः रात्रयोः द्विगुसमासः अस्ति गणरात्रम् इति गणानां रात्रीणां समाहारः अस्ति अस्तु द्विः इति विग्रहवाक्यं किं भवति द्विहः द्वयोः अनयोः समाहारः अनयोः समाहारः अस्तु धन्यवादः अस्तु महोदय किञ्चित् पठतु समापयामः समयः अतीतः यत्र द्वन्द्वतत्पुरुषसमासे उत्तरपदे रात्र अहन् अहः अह च भवति तत्र युगपत् परवल्लिङ्गद्वन्द्वपुरुषयोः रात्रान्हः पुंसि इति एतयोः सूत्रयोः प्रसक्तिः भवति तर्हि किं सूत्रं कार्यं कुर्यात् इति प्रश्नः उदेति समाहारद्वन्द्वः वा समाहारद्विगुः चेत् द्विगुः वा इति भवेत् द्विगुः वा इति भवेत् द्विगुः वा सः नपुंसकम् इति अपवादसूत्रस्यापि प्रसक्तिः भवति अत्र द्वन्द्वतत्पुरुषम् इदानीं द्वन्द्व इति तत्पुरुषस्य भेदः अस्ति तत्र द्वन्द्वसमासे रात्र अहन् अह इति शब्दानां प्रयोगः यत्र अस्ति तत्र परवल्लिङ्गद्वन्द्वतत्पुरुषयोः इति सामान्यसूत्रस्य प्रसक्तिः एवं च रात्रान्हः पुंसि इति सूत्रस्यापि प्रसक्तिः भवति विशिष्टरात्रिशब्दः अहं शब्दः अह शब्दः उक्तः अस्ति अस्मिन् सूत्रे उक्ताः सन्ति अस्मिन् सूत्रे प्रसक्तिः भवति तर्हि अनयोः सूत्रयोः मध्ये किं सूत्रं कार्यं करोति इति प्रश्नः भवति अपि च यत्र समाहारः द्वन्द्वः अस्ति तत्र अथवा समाहारद्विगुः अपि भवितुमर्हति तत्र सः नपुंसकम् इति एकसूत्रमपि प्रसक्तं भवति इति कृत्वा अत्र त्रयाणां सूत्राणां सङ्घर्षः अस्ति यदि रात्रिशब्दः वा अहन् इति शब्दः वा अह इति शब्दः उत्तरपदे अस्ति तस्मिन् सन्दर्भे अत्र पठामि वा भगिनि अग्रे उत्तरम् आम् कृपया पठतु मम किमपि मम स्क्रीन् शेरिङ्ग् गतं पुनः मम पार्श्वे अस्ति खलु सङ्गणके अस्ति अत्र पुरस्तादपवादाः अनन्तरान् विधीन् बाधन्ते नोत्तरान् इति परिभाषा प्रवर्तते अर्थात् पूर्वमेव यः अपवादः अस्ति पूर्वमेव यः अपवादः अस्ति सः अनन्तरस्य विधीन् बाधते न तु उत्तरस्य अपवादसूत्रं समीपवर्तिनं बाधते सघनपुंसकम् इति अपवादसूत्रं पूर्वमस्ति अतः तत् समीपवर्तिनं सूत्रं बाधते अत्र समीपवर्तिनं सूत्रम् अस्ति पर्वलिङ्गद्वन्द्वतत्पुरुषयोः इति अतः अस्याः परिभाषयाः पदेन सघनपुंसकम् इति सूत्रं पर्वलिङ्गं द्वन्द्वतत्पुरुषयोः इति परसूत्रेण या पर्वलिङ्गता विधीयते ताम् अपवादत्वात् बाधते सघनपुंसकम् इति सूत्रं रात्रान्हः पुंसि इति सूत्रस्य अपवादः नास्ति यतोहि तत् समीपवर्ती नास्ति रात्रान्हः पुंसि इति सूत्रेण रात्रान्हाः अन्तः द्वन्द्वतत्पुरुषः पर्वलिङ्गे भवति रात्र अहन् अह अन्तद्वन्द्वतत्पुरुषाः पुंसि इत्यर्थः रात्राह्नाः पुंसि इति सूत्रम् अनन्तरत्वात् पर्वलिङ्गतापवादः अपि
परत्वात् समहार नपुंसकतां बाधते अर्थात् सह नपुंसकम् इति सूत्रमपि बाधते अस्तु परवल्लिङ्गद्वन्द्वतत्पुरुषयोः इति पूर्वसूत्रेण या परवल्लिङ्गता विधीयते तां बाधित्वा रात्रान्हः पुंसि इति अपवादसूत्रेण पुंस्त्वं विधीयते रात्रान्हः पुंसि इति अनन्तरविधिः समीपवर्तिनं बाधते अतः परवल्लिङ्गं द्वन्द्वतत्पुरुषयोः इति सूत्रमेव बाधते अनन्तरस्य विधिर्वा प्रतिषेधो वा इति परिभाषायाः बलेन रात्राङ्गः पुंसि इति अनन्तरविधिः समीपवर्तिनं परवल्लिङ्गद्वन्द्वपुरुषयोः इति सूत्रमेव बाधते अस्तु किमपि अस्ति अस्तु तत्र अंशद्वयमस्ति एकं तत्र पुरस्तादपवादः अनन्तरान् विधिं बाधन्ते नोत्तरान् इति सूत्रस्य अस्ति द्वितीयमस्ति अनन्तरस्य विधिर्वा प्रतिषेधो वा इति द्वयोः परिभाषयोः अत्र उदाहरणमस्ति अत्र त्रीणि सूत्राणि प्रसक्तानि सन्ति पुनः स्मारणार्थं केवलं वदामि तत्र सामान्यशास्त्रमस्ति परवल्लिङ्गद्वन्द्वतत्पुरुषयोः अपि च स नपुंसकं रात्रान्हः पुंसि एवमस्ति अत्र यत्र समासे उत्तरपदे अहन् अहः रात्रिशब्दः प्रयुक्तः अस्ति तत्र यदि अस्तु एवं यदि अस्तु अत्र प्रायः पक्षद्वयम् अस्ति इति चिन्तयामि यदि रात्रि अहन् अहः इति शब्दः प्रयुक्तः अस्ति तु किं द्विगुसमासः इति स्वीकुर्मः द्विगुसमासः अस्ति इति स्वीकुर्मश्चेत् तर्हि परवल्लिङ्गद्वन्द्वतत्पुरुषयोः इति सामान्यशास्त्रस्य प्रसक्ति स नपुंसकम् इत्यस्य अपवादसूत्रस्य अपि प्रसक्ति रात्रान्हः पुंसि इति तत्र प्रतिपद उक्तसूत्रस्य अपि प्रसक्तिः अस्ति इदानीं तत्र परवल्लिङ्गद्वन्द्वतत्पुरुषयोः इति सूत्रं स नपुंसकम् इति सूत्रेण बाधितं भवति यतोहि तत्र द्विगुः द्वन्द्वविषये एव स नपुंसकम् इति स नपुंसकम् इति सूत्रं कार्यं करोति इदानीं रात्रान्हः पुंसि इति प्रतिपद उक्तसूत्रमस्ति तत् किमर्थं न कार्यं करोति इति प्रश्नः उदेति इदानीं स नपुंसकम् इति सूत्रं रात्रान्हः पुंसि इति सूत्रं प्रभाद्य कार्यं करोति वा इति अपि प्रश्नः अस्ति इदानीं तत्र स नपुंसकम् इति पूर्वसूत्रम् अस्ति परवल्लिङ्गद्वन्द्वतत्पुरुषयोः इति सूत्रस्य पूर्वमस्ति एवं रात्रान्हः पुंसि इति सूत्रं परवल्लिङ्गद्वन्द्वतत्पुरुषयोः सूत्रस्य अनन्तरम् अस्ति इति कृत्वा प्रथमसूत्रं स नपुंसकं तदनन्तरं परवल्लिङ्गम् इति सूत्रं तदनन्तरं रात्रान्हः पुंसि इदानीं पुरस्तात् नाम पूर्वम् इति अर्थः पूर्वं यत् शास्त्रमस्ति अपवादरूपेण यत् शास्त्रमस्ति तत् सूत्रं अनन्तरान् विधीन् बाधन्ते अनन्तरान् विधि इत्युक्ते समीपवर्तिनम् इति अर्थः समीपवर्तिनं किम् अस्ति इति चेत् परवल्लिङ्गद्वन्द्वतत्पुरुषयोः एव समीपवर्तिनमस्ति स नपुंसकम् इति यत् अपवादशास्त्रमस्ति तत् शास्त्रं
अपि च पूर्वम् अस्ति तत्शास्त्रं केवलं परवल्लिङ्गद्वन्द्वतत्पुरुषयोः इति सूत्रस्य अपवादसूत्रं भवितुम् इति प्रपाद्य कार्यं करोति। तत्रैव पुरस्तात् अपवादाः अनन्तरान् विधिमेव बाधन्ते न उतरान् इति उक्तमस्ति। न उत्तरान् इति उक्तसामर्थ्यात् सनपुंसकम् इति सूत्रं रात्रान्ः पुंसि यत् इति सूत्रं यत् समीपवर्ती नास्ति तु अनन्तर उत्तरविधिः अस्ति। उत्तरविधिः अस्ति तत् सूत्रं न प्रबाधते, न बाधां करोति इति। तर्हि यत्र द्विगुसमासम् इति उक्तवन्तः, द्विगुसमासे रात्रि अहन् अह शब्दः उत्तरपदे अस्ति, तर्हि तत्र परिभाषा किं वदति इति चेत् तत्र पुरस्तात् अपवादाः इति परिभाषा किं वदति चेत् सनपुंसकम् इति यत् पूर्वसूत्रमस्ति तत् सूत्रं परवल्लिङ्गतत्पुरुषयोः इत्यस्यैव अपवादः भवितुमर्हति, न रात्रान्नः पुंसि इत्यस्य इति कृत्वा तत्र तदनन्तरं अन्यत्र लब्धावकाश इति परिभाषया तत्र रात्रान्नः पुंसि एव प्रसक्तं भवति इति अस्ति। इदानीं द्वितीयभागः अस्ति तां बाधित्वा रात्रान्नः पुंसि इति सम्बन्धे बहु कुत्र अस्ति अस्तु। इदानीम् अस्तु रात्रान्नः पुंसि इति स्वीकुर्मः। तु सामान्यतत्पुरुष उदाहरणं स्वीकुर्मश्चेत् सामान्यतत्पुरुष उदाहरणं यथा पूर्वाह्नः इति आसीत् तत्र परवल्लिङ्गद्वन्द्वतत्पुरुषयोः इत्यस्यापि प्रसक्तिः अस्ति। यथा सामान्यशास्त्रमस्ति रात्रि इति शब्दः प्रयुक्तः अस्ति कृत्वा तत्र प्रतिपदोक्तं सूत्रं रात्रान्नः पुंसि इत्यस्यापि प्रसक्तिः अस्ति। इदानीं तत्र अनन्तरविधिः वा प्रतिषेधो वा इति सूत्रेण तत्र परवल्लिङ्गद्वन्द्वपुरुषयोः इत्यनेन परवल्लिङ्गता या परवल्लिङ्गता प्राप्ता इत्युक्ते परवल्लिङ्गे या लिङ्गं यत् लिङ्गम् अस्ति तद् प्रबाद्य रात्रान्नः पुंसि इत्यनेन पुंस्त्वं विधीयते। तर्हि तत्र अनन्तरस्य विधिर्वा प्रतिषेधो वा इति परिभाषया यः परवल्लिङ्गता अनन्तरविधिः इत्युक्ते तत्र अनन्तरम् इत्युक्ते व्यवधानविहितम् इति प्रायः चिन्त्य व्यवधानरहितमेव अस्ति खलु तत्र समीपवर्तिनम् इत्युक्ते तत्र छेदः न भवति समीपवर्तिनं पूर्वसूत्रं तत्र छेदं विना यत् अस्ति तत्र या परवल्लिङ्गता विहिता तस्यैव पुंस्त्वेन बाधते इति। अनन्तरस्य विधिर्वा प्रतिषेधो वा इति रात्रान्नः पुंसि इति अनन्तरविधिः समीपवर्तिनं परवल्लिङ्गद्वन्द्वतत्पुरुषयोः इति सूत्रमेव बाधते। सत्यम्। इदानीं समीपवर्ति अनन्तरं यत् अस्ति रात्रान्नः पुंसि इति सूत्रस्य अनन्तरं किम् अस्ति परवल्लिङ्गद्वन्द्वतत्पुरुषयोः साक्षात् पूर्वं किञ्चित् समीपे एव अस्ति तु विषयः तु समानमेव अस्ति इति कृत्वा या परवल्लिङ्गता विहिता तस्यैव बाधां करोति रात्रान्नः पुंसि न अन्यत् इति। समीचीनं द्रष्टव्यम् अस्ति। समीचीनं तथैव अस्ति अनन्तरस्य विधिः वा प्रतिषेधः इत्यनेन रात्रान्नः पुंसि इति सूत्रं पूर्वसूत्रमेव समीपवर्तिनं
पूर्वसूत्रमेव बाधते इति कृत्वा इति एवं वक्तुं शक्नुमः। अथवा वक्तुं शक्नुमः यथा अस्माभिः पूर्वम् उक्तं रात्रान्नः पुंसि इति परवलिङ्गद्वन्द्वतत्पुरुषयोः इत्यस्य अपवादः इत्यस्य एव अपवादः, न तु सनपुंसकम् इत्यस्य अपवादः नास्ति। समीपवर्तिनः एव अपवादः, न तु सनपुंसकस्य इत्यस्य अपवादः नास्ति। यथा अस्माभिः उक्तं सनपुंसकं रात्रान्नः पुंसि इत्यस्य अपवादः नास्ति इति उक्तम्, इदानीं विपरीतरीत्या अपि वक्तुं शक्नुमः। रात्रान्नः पुंसि इति सूत्रं सनपुंसकम् इत्यस्य अपवादः नास्ति, केवलं परवलिङ्गद्वन्द्वतत्पुरुषयोः इत्यस्य एव अपवादः। सत्यं, तदपि अस्ति अत्र। यतोहि मम किञ्चित् स्पष्टतार्थं वदामि, परवलिङ्गद्वन्द्वतत्पुरुषयोः इति अनन्तरम् अस्ति पूर्ववद् अश्वबडवौ इति। पूर्ववद् इत्युक्ते प्रायः परवलिङ्गं भवति अश्वबडवौ इति। तदनन्तरं हेमन्तशिशिर वहोरात्र वा छन्दसि इति अस्ति। प्रायः छन्दसि अपि तत्र परवलिङ्गतां विददाति इति कृत्वा तत्र परवलिङ्गता एव तत्र विषयः अस्ति, तम् एव तत्र रातनः पुंसि इति सूत्रं बाधते इति अस्ति। यद्यपि सूत्रद्वयं मध्ये अस्ति तथापि सत्यं। भगिनि एते परिभाषा कुत्र लभति? अस्माभिः पूर्वं पठितं। भवती कुत्र अस्ति? तिस्रः परिभाषाः पठिताः खलु? तत्र तत्पुरुषसमासः, सामान्यतत्पुरुषसमासः इति करपत्रस्य अन्ते पश्यतु, लिङ्क् अस्ति। सामान्यतत्पुरुषसमासः इत्यत्र लिङ्क् अन्ते पश्यतु, तत्र तिस्रः परिभाषाः सन्ति। तिस्रः परिभाषाः अस्तु, तर्हि अत्र स्थगनं कुर्मः, समयः अतीतः, क्षन्तव्यं। क्षम्यतां, अधिकं सम्यक् स्वीकृतं। नास्ति चिन्ता, अत्र स्थगनं कुर्मः। धन्यवादः, नमस्कारः। धन्यवादः, नमस्कारः। किम् अस्ति पुष्पा भगिनी, मध्ये न श्रूयते, किं वदति? Again we have to go again one more time this particular paragraph again. Okay. अग्रिमसप्ताहे पुनः कुर्मः। अस्तु अस्तु, समीचीनम्। धन्यवादः।